वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् नमो गणपते नमः प्रमथपते नमस्ते त्र्यम्बोदराय दन्ताय विघ्नविनाशिने शिवदुर्गाय श्रीवरदमूर्ते नमः चण्डीश्वरगोत्रोद्भवस्य नन्दय्यानामधेयस्य यजमानस्य चण्डीश्वरगोत्रायाः सरोजिनी नाम्न्याः अञ्जय्यानामधेयस्य यजमानस्य चण्डीश्वरगोत्रायाः सरोजिनी नाम्न्याः यजमानायाः अनुकूलं प्रेच्छ प्रतिकूलं नाशे नाशय आपदो नाशे नाशय संपदो वृद्धे वृद्ध्य सकल रोगान् नाशे नाशय सकल व्याधीन् निकृन्ते निकृन्दय सर्वशत्रुपीडां दम्बर सर्वदारिद्र्यं मोचे मोचय सकल मनोरथान् साधे साधय ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये श्री महागणाधिपतये नमः दिव्यश्री परिमलगन्धान् धारयामि गन्धोपरि हरिद्रा कुङ्कुमं समर्पयामि अक्षतां समर्पयामि ओम गणानां नमामि कविं कवीनामुपमश्रवस्तमं ओम श्री महागणपते नमः ओम गणपते नमः ओम एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् ओम तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् नमो गणपते नमः प्रमथपते नमस्ते त्र्यम्बोदराय दन्ताय विघ्नविनाशिने शिवदुर्गाय श्रीवरदमूर्ते नमो नमः चण्डीश्वरगोत्रास्य अञ्जय्यानामधेयस्य यजमानस्य सरोजिनी नाम्न्याः यजमानायाश्च अनुकूलं प्रेच्छ प्रतिकूलं नाशे नाशय आपदो नाशे नाशय संपदो बन्धे बन्ध्य सकल रोगान् नाशे नाशय सकल व्याधीन् निकृन्ते निकृन्दय सर्वशत्रुपीडां दम्बर सर्वदारिद्र्यं मोचे मोचय